दशमस्कन्धः अथ चतुरशीतितमोऽध्यायः 84th chapter from sloka 30. नारद उवाच नाति चित्रमिदं विप्रा वसुदेवो बुभुत्सया मत्वार्भकं यन्नः पृच्छति स्वेय आत्मनः कृष्णं मत्वार्भकं यन्नः पृच्छति स्वेय आत्मनः कृष्णं मत्वार्भकं यन्नः पृच्छति स्वेय आत्मनः नारदोवाच नातिचित्रमिदं विप्रा वसुदेवो बुभुत्सया कृष्णं मत्वार्भकं यन्नः पृच्छति श्रेय आत्मनः कर्षो हि मर्त्यानाम् अनादरणकारणम् गाङ्गं हित्वा यथान्यामः तत्रत्यो याति शुद्धये गाङ्गं हित्वा यथान्यामः तत्रत्यो याति शुद्धये गाङ्गं हित्वा यथान्यामः तत्रत्यो याति शुद्धये अनुभूतिकालेन लयोत्पत्त्यादिनास्य वै वतो नस्मा च गुणतो न कुतश्च नरिष्यति कर्म परिपाक गुण प्रवाह अव्याहतानुभवम् ईश्वरमद्वितीयम् प्राणादिभिस्वविभवैरुपगूढमन्यो सूर्यमिव मेघ इमोपरागैः मुनयो राजन्नाभाष्यानकदुन्दुभिम् शृण्वतां राज्ञां तथैव अच्युत रामयोः कर्म निर्हारयेष साधु निरूपितः कर्मणा कर्म निर्हारयेष
यच्छ्रद्धया इदे कृष्णं सर्वयज्ञेश्वरं मखैः यच्छ्रद्धया इदे कृष्णं सर्वयज्ञेश्वरं मखैः कर्मणा कर्मणिरहार एव साधुनिरूपितः यच्छ्रद्धया इदे कृष्णं सर्वयज्ञेश्वरं मखैः तस्योपशमोऽयं वै कविभिः शास्त्रचक्षुषा तस्योपशमोऽयं वै कविभिः शास्त्रचक्षुषा चित्तस्योपशमोऽयं वै कविभिः शास्त्रचक्षुषा दर्शितः सुगमो योगो धर्मश्चात्ममुदावहः दर्शितः सुगमो योगो धर्मश्चात्ममुदावहः दर्शितः सुगमो योगो धर्मश्चात्ममुदावहः चित्तस्योपशमोऽयं वै कविभिः शास्त्रचक्षुषा दर्शितः सुगमो योगो धर्मश्चात्ममुदावहः भयं प्रत्ययनः पन्था द्विजातेर्गृहमेधिनः अयं स्वस्त्ययनः पन्थाः द्विजाते गृहमेधिनः अयं स्वस्त्ययनः पन्थाः द्विजाते गृहमेधिनः श्रद्धया आप्तवित्तेन शुक्लेन युज्येत पूरुषः श्रद्धया आप्तवित्तेन शुक्लेन युज्येत पूरुषः श्रद्धया आप्तवित्तेन शुक्लेन युज्येत पूरुषः यच्छ्रद्धया आप्तवित्तेन शुक्लेन युज्येत पूरुषः वित्तेषणां यज्ञदानैः गृहैर्दारसुतेषणाम् आत्मलोकैषणां देवकालेन विसृजेत् बुधः ग्रामे त्यक्तेषणा सर्वे ययोर्धीरास्तपोवनम् मैत्रीभिर्द्विजो जातो देवर्षि पितॄणां प्रभो यज्ञाद्ययन पुत्रैस्तानि अनिस्तीर्य त्यजन्पतेत् सम्प्रत्यमुक्तो द्वाभ्यां वैरिषि पुत्रोर्महामते देवर्णमुन्मुच्य निर्णो शरणो भव देव भवानूनं भक्त्याः परमया हरिम्
जगदामीश्वरं प्रार्चः स यद्वा पुत्रतां गतः जगदामीश्वरं प्रार्थः सयत्वां पुत्रतां गतः जगदामीश्वरं प्रार्थः सयत्वां पुत्रतां गतः वसुदेव भवान् नूनं भक्त्या परमया हरिं जगदामीश्वरं प्रार्थः सयत्वां पुत्रतां गतः उवाच तद्वचनं श्रुत्वा वसुदेवो महामनाः तान् ऋषीन् ऋत्विजो वव्रे मूर्धानं प्रसाद्य च ऋषयो राजन्वृता धर्मेण धार्मिकम् अयाजयन् क्षेत्रे मखैः उत्तमकल्पकैः तद्दीक्षायां प्रवृत्तायां ऋष्णयः पुष्करस्रजः माता सुवाससो राजन् राजानः सृष्ट्वलङ्कृताः मनुष्यश्च मुदिता निष्ककण्ठ्यः सुवाससः दीक्षाशालामुपाजग्मुः आलिप्ता वस्तुपानयः मृदङ्गपटः शङ्खभेर्यानकादयः नटनर्तक्यः तुष्टुवुः सूतमागधाः नटनर्तक्यः तुष्टुवुः सूतमागधाः कंठ्यो गन्धर्व्यः संगीतं सह भर्तृकाः
विधिवदक्तम् अभ्यक्तं ऋत्विजः विधिवक्तं तम् अभ्यसिञ्चन् विधिवक्तम् अभ्यक्तं ऋत्विजः विधिवदक्तं अभ्यसिञ्चन् विधिवदक्तम् अभ्यक्तं ऋत्विजः अभ्यसिञ्चन् विधिवदक्तम् अभ्यक्तं ऋत्विजः तम् अभ्यसिञ्चन् विधिवदक्तम् अभ्यक्तं ऋत्विजः पत्नीभिः अष्टादशभिः सोमराजमिवोढुभिः प्राबन्धुकूलवलयेन हारनूपुरकुण्डलैः स्वलङ्कृताभिर्विभवौ दीक्षितो जिनसंवृतः ऋत्विजो महाराज रत्नकौशेयवाससः विरेजुस्ते यथा वृत्रहनोध्वरे रामश्च कृष्णश्च स्वैर्बन्धुभिरन्वितौ स्वसुतैर्दारैर्जीवेशौ स्वविभूतिभिः यज्ञं विधिना अग्निहोत्रादिलक्षणैः प्राकृतैर्वैकृतैर्यज्ञैः रव्यज्ञानक्रियेश्वरम् विधिना अग्निहोत्रादिलक्षणैः प्राकृतैर्वैकृतैर्यज्ञैः द्रव्यज्ञानक्रियेश्वरम्
ऋत्विग्भ्यो ददात् काले यथा नातन् स दक्षिणाः अलङ्कृतेभ्यो अलङ्कृत्य गोभूकन्या महाधनाः संयाजाववृत्तिः चरित्वा ते महर्षयः राम हृदे विप्रायजमान पुरःसराः अलङ्कारवासांसि वन्दिभ्यो तथा स्त्रियः अलङ्कृतो वर्णाश्वभ्योऽन्येन भूयसा बन्धुं सदारां ससुतान् पारिबर्हेण भूयसा कोसलकुरून् काशिकेकयसिञ्जयान् कोसलकुरून् काशिकेकयसिञ्जयान्